दशकम् अम्बत्रणं ब्रह्मगर्वशमनौ वसन्ततिलकम् निरीक्षितं ते भूमादिरेगमभिवीक्ष्य ददाघमोक्षे ब्रह्मा वरीक्षिदुमना सपरोक्षभावं निन्ये धत्सगणान् प्रविदत्यमायां वत्सानवीक्ष्य विवशे पशुपोत्करे तान् आने दुकाम इव द्रातुमदानुवर्ति त्वं सामि भुक्तकबलो गदवांसदानीं भुक्तां स्थिरोधितसरोध भवकुमारान् वत्साहितस्तदनुगोभगणायिधस्त्वं शिक्यादिबाण्डमुरलीगवलादिरूपः प्रागुद्विहृत्य विपिनेषु चिराय सायं त्वं माय बहुधा व्रज त्वामेव शिक्यगवलादिमयं दधानो भूयस्त्वमेव पशुवत्सगबालरूपः गोरूपिणीभिरभिगो भवधूमयीभिः आसाधितोऽसि जननीभिरधिप्रहर्षाद् जीवं हिकञ्जिदभिमानवशात् स्वकीयं मत्वादनूजैदिरागभरं वहन्त्यः आत्मानमेव तु भवन्दमवाप्यसूनुं प्रीतिं ययुर्नति गावः एवं प्रधिक्षणविजृम्भिदहर्षभारा निःशेषगोपगणलालितभूरिमूर्तिं त्वामग्रजो बिबुबुधे किल वत्सराङ्गे ब्रह्मात्मनोरभिमहान् युवयोर्विशेषः वर्षावधौ नवपुरातनवत्सपालान् दृष्ट्वे विवेकमसृणे द्रुहिणी विमूढे प्रादीदृशप्रदिनवान्मगुडां गदादी भूषांश्च दुर्भुजयुजः सजलाम्बुदाभान् प्रत्येकमेव कमलापरिलालिताङ्गान् भोगीन्द्रभोगशेनान्नयनाभिरामान् लीलानिमीलितदृशः सनगादियोगी व्यासेविधान् कमलभूर्भवदो ददर्शा नारायणाकृतिमसंख्यतमां निीक्ष्य सर्वत्र सेवगमभिस्वमवेक्ष्य मा दाता मायानिमग्नहृदयो विमुमोहयावादे गो बभूविधददा कबलार्धवाणिः नश्यन्मदे तदनु विश्वपदिं मुहुस्त्वां नत्वा च नु तव दिदाधरि धामया ते पोते समं प्रमुदिदे प्रविशन्निकेतं वादालयाधिपविभो परिपाहिरोखाद् श्रीहरेण वा गोपिगाजीवनस्मरणं गोविन्द गोविन्द श्रीगुरुवारपाशरणम्